दशकमुपद वामनावतारं शक्रेण संयतिहतोऽपि बलिर्महात्मा शुक्रेण जीविततनुक्रतुवर्धिदोष्मा विक्रान्तिमान् भयनिलीनसुरां त्रिलोकीं चक्रे वशे स तव चक्रमुखादभीदः पुत्रार्तिदर्शनवशादधिर्विषण्णा तं काश्यपं निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदिदं हि पयोव्रदाख्यं सा द्वादशाहमचर त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्या श्यामश्च दुर्भुजवपुः स्वयमाविराशीः नम्रां च तामिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासि त्वं काश्यपे तपसि सन्निधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तं पुण्याश्रमं तमभिवर्षदि पुष्पवर्षैर् ഹർകുലേ സുരകുലേ കൃതൂര്യഘോഷേ ബധ്വാഞ്ജലിം ജയ ജയേതി നുത പൃഭ്യം ത്വം തക്ഷണേ പടുതമം വഡുരുപമാധാപതിമുഖൈരുപനീയമൗഞ്ജീദാജിനക്ഷവലയാധിർച്ചന दे दीप्यमानवपुरीशकृताग्निकार्यस्त्वं प्रास्तिधा बलिगृहं प्रकृताश्वमेधं गात्रेण भाविमहिमोचितगौरवं प्राग्व्या वृण्देव धरणीं चलयन्नयासि छत्रं परोष्मतिरणार्धमिवा दण्डं च दानवजनेष्विव तां नर्मदोत्तरतडे हयमेधशालाम् आसेदुषि त्वैरुच तव रुद्धनेत्रैः भास्वान् किमेष दहनो नु सनत्कुमारो शुक्रमुखैः शशङ्के आनीतमाशुभृगुभिर्महसाभिभूतैस्त्वां रम्यरूपमसुरपुळकावृताङ्ग भक्त्या समेत्य सुकृती परिणिज्य पादौ तत्तोऽयमन्वधृतमूर्ध्निदीर्थ प्रह्लादवंशजतया क्रदुभिरुद्विजेषु विश्वासतोऽनु तदिदं विलेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाळ्यम् விபோ சோ விபுரால விருபுராலயாராயண அகில பகவன் நமஸ்தே கோவிந்த கோவிந்த சங்கீர்த்தன நமஸேவிமசீர்த்தனோரி பாஹி மாம் பாஹ